ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे सर्वादौ अस्माभिः तत्र चतुर्थात् अचः ऊर्ध्वस्य लोपो वाच्यः इति वार्तिकं पठितं। तस्य अनुकम्पितः बृहस्पतिदत्तः बृहस्पतिकः इति उदाहरणं दृष्टम्। अनजादौ च विभाषालोपो वक्तव्यः इति अग्रिमं वार्तिकं दृष्टं। देवदत्तकः देवकः इति रूपद्वयं तस्य साधितं। लोपः पूर्वपदस्य च इति वार्तिकेन तत्र दत्तिकः दत्तीयः दत्तिलः दत्तकः इति इमानि चत्वारि रूपाणि साधितानि। तदनन्तरं विनापि प्रत्ययं पूर्वोत्तरपदयोर्लोपो वक्तव्यः इति वार्तिकं पठितं। देवदत्तः दत्तः देवः सत्यभामा भामा सत्या इति इमानि रूपाणि तत्र साधितानि। ततश्च उवर्णाल्ल इलस्य च इति वार्तिकं पठितं। भानुदत्तः भानुलः इति रूपद्वयं तत्र साधितं। ऋवर्णादपि इति अग्रिमं वार्तिकं पठितं। सवित्रियः सवितृलः इति तत्र ऋवर्णादपि इति वार्तिकवर्जम् अन्यानि वार्तिकानि इतः पूर्वं चतुर्थादच ऊर्ध्वस्य लोपो वाच्यः इति इमानि भाष्ये कथितस्य श्लोकवार्तिकस्य व्याख्यानभूतानि। अतः सर्वम् इत्थम् अत्र व्याख्याय तदनन्तरं श्लोकवार्तिकमपि ग्रन्थकारः लिखितवान्। चतुर्थादनजादौ वा लोपः पूर्वपदस्य च अप्रत्यये तथैवेष्टः वर्णाल्ल इलस्य च इति तत्र अस्माभिः पठितम्। तदनन्तरं सूत्रम् अग्रे अस्माभिः तत्र पठितं। प्राचामुपादेर्डज्भुजौ च इति तस्य अर्थः दृष्टः। उपशब्दपूर्वात् प्रातिपदिकात् पूर्वविषये अडच् उच् एतौ स्तः इति। ततः चाद्यथा प्राप्तं नाम पक्षे तत्र कप्रत्ययोऽपि भवति इत्यपि तत्र दृष्टम्। प्राचां ग्रहणं तु पूजार्थमेव अत्र वर्तते इति तदुक्तम्। अनुकम्पितः देवदत्तः उपडः उपकः इति रूपम् अपि तत्र अस्माभिः साधितं। ततश्च उपियः उपिलः उपिकः उपेन्द्रदत्तकः इति आहत्य षड्रूपाणि अस्य सूत्रस्य उदाहरणत्वेन अत्र भवन्ति। ततः जातिनाम्नः कन् इति सूत्रम् अस्माभिः पठितम्। तस्य अर्थः दृष्टः। जातिनाम्नः यः मनुष्यनामधेयः तस्मात् कन् स्यात् अनुकम्पायां नीतौ च इति। सिंहकः शरभकः रासभकः इति इमानि रूपाणि तत्र साधितानि। तदनन्तरं द्वितीयं सन्ध्यक्षरं चेत् तदादेर्लोपो वक्तव्यः इति वार्तिकम् अस्माभिः दृष्टम्। द्वितीयः स्वरः तत्र सन्ध्यक्षरभूतः वर्तते। आ ए तत्र एयो अयौ इत्यादिषु तदादेः लोपः एव भवति इति। अतः कहोडः
इत्यत्र कहोड् इत्यत्र ओड् इत्यस्य लोपः भवति, कः इति अवशिष्यते। ठचि सति कहिकः इति रूपं तत्र सिद्धं भवति। एतावत् पठित्वा गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। कहोड् इति ऋषिविशेषस्य नामेदम्, अत्र द्वितीयः अच् सन्ध्यक्षरं तदादेर्लोपः इति, न तु तदूर्ध्वस्य इति। एतावान् विषयः, एतावद् विवेचनम् अस्माभिः गते पाठे पठितम्। अनुकम्पितः कहोडः इति च इत्यस्मिन् विग्रहे च अथवा इत्यस्मिन् अर्थे च कहिकः इति उदाहरणं तत्र अस्माभिः साधितम्। अयं त्रयोदशः पाठः अस्य प्रकरणस्य तद्धितेषु प्रागिवीयाख्यप्रकरणस्य प्रवृत्तः। अधुना तावत् चतुर्दशः पाठः तत्र तद्धितेषु प्रागिवीयप्रकरणस्यास्य अस्माकं क्रमे आरब्धः भवति। तत्र अग्रे वार्तिकम् अस्ति। व्याख्याता इङ्गितं करोति एकाक्षरेति। मूले पश्यामः। एकाक्षरपूर्वपदानाम् उत्तरपदलोपो वक्तव्यः इति अस्ति। एवं किल? तत्र एकाक्षरपूर्वपदानाम् इति षष्ठीविभक्तेः बहुवचनं भवति। उत्तरपदलोपः इति प्रथमान्तं भवति। वक्तव्यः इत्यपि च तत्र प्रथमान्तं भवति। ततः व्याख्याता कथयति व्यञ्जनसहितम् एकः अच् एकाक्षरम्। अक्षराणि द्विविधानि खलु, स्वराक्षराणि व्यञ्जनाक्षराणि। परन्तु प्रकृते व्यञ्जनसहितम् एकः अच् तस्य एकाक्षरत्वं स्वीक्रियते। एकाच्कम् इति यावत् एकाक्षर इत्यस्य विग्रहः दर्शितः। विग्रहदर्शनपूर्वकं वार्तिकस्य अर्थस्यापि विवेचनं कुर्वन्नस्ति ग्रन्थकारः। कथयति तथाविधं पूर्वपदं येषां पदानां तानि एकाक्षरपूर्वपदानि, एकमेव अक्षरं यत्र भवति। कथयति तेषां मध्ये उत्तरभूतानि पदानि यावन्ति तेषां लोपः स्यादित्यर्थः। एवं खलु? तेषां मध्ये नाम एकाक्षरपूर्वपदानां मध्ये, नाम एकाक्षरपूर्वपदानि यानि वर्तन्ते तेषां पूर्वपदं यद् वर्तते तत्तु एकाक्षरमपेक्षितं। ततः अनन्तरम् उत्तरभूतानि यानि कानि अपि पदानि वर्तन्ते तेषां सर्वेषामपि लोपः भवति इति अस्य वार्तिकस्य अर्थः भवति। समीचीनम्। अग्रे कथयति इह उत्तरपदशब्दो यौगिकः। एवं खलु? न तु समासस्य चर्मावयवे रूढः। उत्तरपदं नाम एतावता अस्माभिः समासादिषु अथवा अन्यत्रापि समासस्य चर्मावयवभूतः। चर्म नाम अन्तिमः, चर्मः नाम अन्तिमः। अन्तिमं यत् पदं भवति तदेव उत्तरपदम् इति व्यवह्रियते। सः अर्थः अत्र नास्ति। यौगिकः। ततः अग्रे यावन्ति अपि पदानि सन्ति अथ उत्तरतः यत्किमपि
पदजातं यः कोऽपि पदसमुदायः वर्तते सः सर्वोऽपि अत्र गृह्यते। कथयति द्वितीयादच ऊर्ध्वम् इत्यनेन द्वितीय अजविशिष्टस्य लोपे अप्राप्ते वचनम् इदम्। एवं किल तत्र वागाशीर्दत्तः वाचिकः इत्यस्य इति उदाहरणम् अस्माभिः साधनीयं वर्तते। तत्र वागाशीर्दत्तः इत्यत्र द्वितीयः अच् भवति, गकारोत्तरवर्ती आकारः, तस्य तु लोपः न भवति। केन? द्वितीयादच ऊर्ध्वम् इत्यनेन सूत्रेण, ठाजादा ऊर्ध्वं द्वितीयादचः इत्यनेन सूत्रेण। एवं किल तर्हि वागाशीर्दत्तः इति चेत् यदि द्वितीयम् अच् परिगणयेम, यथा तत्र देवदत्त इत्यत्र द्वितीयः अच् वकारोत्तरवर्ती अकारः, ततः अनन्तरं विद्यमानः सर्वोऽपि भागः लुप्यते स्म। तथा यदि वागाशीर्दत्तः इत्यादिषु कुर्मः तर्हि वागाशीर्दत्तः ठच् तस्य स्थाने इकः वागाशीर्, तत्र वागा इत्यत्र गकारात् परतः यः आकारः अस्ति तस्मात् अपि परतः शीर्दत्तः इत्यस्य लोपः स्यात्। वागा इक गुणः वागेकः इति अनिष्टं रूपं स्यात्, अथवा वाग् इक इत्यवस्थायां तदेव भत्वात् आकारस्य लोपे सति वाग् इक वागिका सुप्रत्यये सस्य ऋत्वविसर्गे सति वागिकः इति अनिष्टं रूपं स्यात्। तदिदं तु नापेक्षितम्। अतः तदेव व्याख्याता कथयति इत्यनेन द्वितीय अच् विशिष्टस्य नाम द्वितीय अच् सहितस्य लोपः अपेक्षितः। वागाशीर्दत्तः इत्यत्र द्वितीयः अच् अस्ति तत्सहितस्य उत्तरतः यावनपि भागः वर्तते आशीर्दत्तः, तस्य समग्रस्यापि लोपः अत्र अभीष्टः वर्तते। वाचिकः इति रूपम् अग्रे साधयिष्यते, परन्तु सः लोपः तु ठाजादावूर्ध्वं द्वितीयादचः इत्यनेन सूत्रेण न प्राप्यते। अतः इदं वचनं वार्तिककृता व्यधायि अथवा वार्तिककृता अत्र कृतम्। समीचीनं। कथयति अग्रे, उदाहरणं प्रस्तौति। वागाशीर्दत्त इति मम टीकायां वागशीर्दत्तः इति जातमस्ति, तत्र आकारः योजनीयः। वागाशीर्दत्त इति यतः मूले वागाशीर्दत्त इत्येव खलु दृश्यते, अतः कथयति वाचि आशीः यस्य न तु मनस्येव सः वागाशीः। एवं खलु तेन दत्तः वागाशिषा दत्तः यः इति विग्रहः भवति। तर्हि वागाशीर्दत्त इति सिद्ध्यति खलु। अग्रे कथयति, नाम विग्रहप्रकारम् अग्रे कथयति। यद्वा आशासनम् आशीः वाचान् नैव वाचा आशीः वागाशीः। एवं खलु। तृतीयः समासः कथयति कर्तृकरणे कृता बहुलम् इति समासः, तदेव कथयन्नस्ति। तया वागाशिषा दत्तः इति विग्रहः। एवं खलु, नाम एवं रीत्या अत्र विग्रहः प्रकारद्वयेन विग्रहः सम्भवति इति। समीचीनम्। अग्रे कथयति वाक्करणकाशासनेन, नाम वाक्करणकाख्यं यद् आशासनं वर्तते तेन, आशासनं नाम तदेव आशीर्दानम् अथवा आशिषां करणं, वाक्करणकाशासनेन दत्तः इत्यर्थः। कस्य? वागाशीर्दत्तः इत्यस्य।
एवं खलु कथयति वाचिक इति नाम रूपं साध्यते वागाशीर्दत्तः वाचिकः इति भवति। अग्रे कथयति वागशीर्दत्तः पुनः अशुद्धिः वर्तते अत्र आकारम् एव योजयामः यदि भवतां पाठः सम्यक् अस्ति तर्हि तु चिन्ता नास्ति। वागाशीर्दत्तशब्दात् ठचि बह्वचो मनुष्यणां नष्ठजुवा इति वा? अस्तु आं सत्यं तेन एव ठचि कथयति आम् तत्र ठचि अस्तु पुनः पठामि क्षन्तव्यः वागाशीर्दत्तशब्दात् ठचि वाग् इत्येकाक्षरपूर्वपदात् पूर्वपदं किमस्ति वाक् इति अस्ति खलु तद् एकाक्षरम् अस्ति यतोहि एकः एव अक्षरम् एकः एव अच् सहि अच् तत्र दृश्यते व्यञ्जनसहितं च तत् सहितश्च सः अच् वर्तते वागित्येकाक्षरपूर्वदात् परयोः आशीर्दत्तशब्दयोः लोपे सति अन्तर्वर्तिविभक्त्या पदत्वम् आश्रित्य एवं खलु किमवशिष्यते वाग् आशीर्दत्ता कथयति नैव आशीर्दत्ता इति यदि गतः अस्तु पश्यामः किं कथयति अन्तर्वर्तिविभक्त्या पदत्वम् आश्रित्य नाम पदत्वं भवति प्रवृत्तजस्त्वकुत्वयोः इकाराश्रयभत्वेन पदत्वबाधात् निवृत्तौ वाचिकिति रूपम् इति केचित् इति एवं खलु पश्यन्तु वागाशीर्दत्त इति अस्ति खलु आशीर्दत्त इत्यस्य लोपः कृतः तर्हि किम् अवशिष्टं वाग् ठस्य इकादेशः वाग् इका इदानीम् इक् इति तु अजादिः वर्तते स्वादिरपि वर्तते अतः वाग् इत्यस्य पदसंज्ञा न तिष्ठति पदसंज्ञा यदि न तिष्ठति कुतः न तिष्ठति यतोहि भसंज्ञायाः प्राप्तिर्भवति यचिभम् इत्यनेन पदसंज्ञा यदि च न तत्र तिष्ठति तर्हि पदसंज्ञायाः अभावे भसंज्ञा पदसंज्ञायाः बाधिका भवत्येव खलु तर्हि पदसंज्ञायाः अभावे भसंज्ञया नाम भसंज्ञया पदसंज्ञायाः बाधे कृते तत्र पदसंज्ञाम् आश्रित्य यानि कार्याणि प्रवृत्तानि तानि अपि न तिष्ठेयुः निमित्ताभावे नैमित्तिकस्याप्यपायः पदसंज्ञाम् आश्रित्य कुत्वं प्रवर्तते अर्थात् वाच् शब्दः मूलतः भवति तस्य ककारादेशः नाम कुत्वमादौ भवति वाक् इति आगच्छति तदनन्तरं तस्य जष्टुम् अपि भवति पदान्तजष्टुं तदिदं द्वयमपि पदत्वम् आश्रित्य प्रवर्तते तदिदं पदद्वयं नैव तदिदं कार्यद्वयम् अन्तर्वर्तिनीं विभक्तिम् आश्रित्य नाम समासे या विभक्तिः लुप्ता भवति तां विभक्तिम् आश्रित्य इदं पदकार्यद्वयं प्रवृत्तं भवति परन्तु अनयोः द्वयोः निवृत्तिः पदसंज्ञायाः निवृत्तौ सत्यां जायते खलु पदसंज्ञा एव नास्ति तर्हि पदसंज्ञाम् आश्रित्य यानि कार्याणि प्रवर्तन्ते तानि अपि कथम् अर्थात् न भवन्ति अतः सः चकारः तथैव तत्र तिष्ठति वाच इक वाचिका सुप्रत्ययः सस्य ऋत्वविसर्गे सति वाचिकः इति रूपं तत्र सिद्ध्यति इति केचित् कथयन्ति इत्युच्यते एवं खलु अग्रे कथयति नाम
वस्तुतस्तु न वस्तुस्थितिः का वर्तते तत् अत्र विमर्शः कश्चन क्रियते। वस्तुतस्तु ठचि इकादेशात् प्राक् ठावस्थायामेव उत्तरपदलोपे कर्तव्ये। वागाशीर्दत्त ठच् इति खलु स्थितिः भवति। वागाशीर्ठ तत्र कथयति ठावस्थायामेव, यतः तत्र ठावस्थायामेव उत्तरपदस्य लोपः अत्र कर्तव्यः। एवं खलु, यतोहि ठाजादावूर्ध्वं द्वितीयादचः इति इत्यस्य एव प्रपञ्चभूतमिदं वार्तिकं खलु। तेन न प्राप्तं, परन्तु अत्र एतेन वार्तिकेन उच्यमानं वर्तते मुख्यं कार्यं तु परन्तु समानं। ठाजादावूर्ध्वं नाम ठचि परतः इति, तस्य ठचि परतः एव तत्र प्रवर्तते लोपः इति वायुकः इति रूपसाधनवेलायाम् अस्माभिः विस्तरेण चर्चितम्। अतः वस्तुस्थितिं पुनः स्मारयन् कथयन् अस्ति। वस्तुतस्तु ठचि इकादेशात् प्राक् ठावस्थायामेव उत्तरपदलोपे कर्तव्ये। एवं खलु। असिद्धत्वात् न पूर्वं, असिद्धत्वात् न पूर्वं कुत्वादिप्रवृत्तिरित्याहुः। उत्तरपदलोपे कर्तव्ये प्रकृते कुत्वविधानं क्व वर्तते? त्रिपाद्यां वर्तते। चौः कुः। जष्टविधानं क्व वर्तते? तदपि त्रिपाद्यां वर्तते। अतः असिद्धत्वादेव तयोः निवृत्तिः भवति, तयोः अत्र प्रवृत्तिः न भवति। उत्तरपदलोपे कर्तव्ये। उत्तरपदलोपः तत्र सपादसप्ताध्यायी वर्तते। यतोहि ठाजादावूर्ध्वम् इति सूत्रं, ठाजादावूर्ध्वं द्वितीयादचः इति सूत्रं सपादसप्ताध्याय्यां वर्तते। वा न वा? अपि च तत्रैव इदं वार्तिकं खलु पठ्यते, यदस्माभिः पठ्यमानं वर्तते। किम्? एकाक्षरपूर्वपदानाम् उत्तरपदलोपो वक्तव्यः इति। अतः तदेव सपादसप्ताध्याय्याः कार्ये कर्तव्ये त्रिपाद्याः अत्र असिद्धत्वादेव प्रवृत्तिर्न भवति इति कृत्वा तत्र न पूर्वं कुत्वादिप्रवृत्तिः, पूर्वं कुत्वादिप्रवृत्तिः न भवति इति भावः। अग्रे अत्र सन्ति केचन विचाराः। यद्यपि इति केचिदिति कृत्वा यदस्माभिः पूर्वं साधितं तदेकमादाय अपि भवन्तः साधयन्ति चेत् पर्याप्तम् अस्ति। इतः अग्रे अत्र उद्ग्रन्थस्थाः विचाराः क्रियमाणाः वर्तन्ते। कुतः? या पङ्क्तिः अधुनैव अस्माभिः पठिता वस्तुतस्तु ठचि इति। सैद्धान्तिकः उद्ग्रन्थस्थः विचारः च उच्यमानः वर्तते। प्रौढमनोरमा-ग्रन्थस्य विचारः, शेखरग्रन्थस्य च विचारः। अतः यावत् शक्यम् एतत् शृणुमः, अवगन्तुं यत्नं कुर्मः। कथयति, यद्यपि द्वितीयादच ऊर्ध्वस्य शीर्षशब्दस्य लोपे वागा इक इति स्थिते, एवं खलु, एतावत्तु सरलमस्ति। अग्रेपि एषा पङ्क्तिः सरला अस्ति। यस्येत्याकारलोपे, एवं खलु, वाग् इक कथयति उक्तरीत्या कुत्वजस्तयोः निवृत्तौ, यथा असिद्धत्वविचारः अत्र उच्यमानः वर्तते, तर्हि कुत्वजस्त्वयोः निवृत्तौ वाचिक इति सिद्ध्यति इति। नाम ठाजादावूर्ध्वं द्वितीयादचः इत्यनेनापि सिद्ध्यति। नाम इत्यनेन तत्र द्वितीयः यः अच् वर्तते, गकारात् परतः आकारः, एवं खलु। तस्मात् परतः यदि लोपः भवति, वार्तिकेन लोपः यदि न क्रियेत, तदा तेनापि सेत्स्यति। यतः असिद्धत्वयुक्तिः या वस्तुतः इत्यतः युष्माभिः आरब्धा वर्तते, तां युक्तिं यदि पश्येम, आश्रयेम, तर्हि तु इदं वार्तिकमेव नापेक्षितम्। कथयति, तथापि यद्यपि इत्येवं रीत्या पक्षमारब्धवान्, तथापि कथयति, आकारलोपस्य स्थानिवत्वेन, एवं किल, यस्य चैतन्येन आ इत्यस्य लोपः क्रियते खलु,
स्थानिवत्वेन लोपः आदेशः स्थानी आ अतः लोपः आवत् स्यात् इति कृत्वा आकारान्तस्य इकम् आश्रित्य भत्वे इदानीं स्थानिवत्वेन आकारः लब्धः इदानीम् इक् परतः वर्तते ठस्य स्थाने इकादेशं कुर्मः अतः आकारान्तस्य इदानीं भसंज्ञा भवति कथयति भत्वे सति आकारान्तनिष्ठभत्वेन एवं खलु नाम आकारान्ते अस्ति यद् भत्वं तेन चकारान्तनिष्ठपदत्वस्य अव्याघातात् नाम चकारान्तनिष्ठपदत्वं यद् वर्तते नाम आकारान्ते इदानीं भत्वं वर्तते एकमाश्रित्य स्थानिवद्भावेन समीचीनं तत्र ततः पूर्वं चकारान्तः यावान् भागः वर्तते तस्य वस्तुतः गकारः अस्ति तत्र परन्तु ततोपि मूलतः शब्दः कः वाच् इति वर्तते सम्यक् कथयति चकारान्तनिष्ठपदत्वस्य अव्याघातात् नाम तस्य पदत्वस्य कृते कोऽपि व्याघातः नास्ति तस्य कापि क्षतिर्नास्ति कथयति कुत्वजस्त्वयोः वागिक इति स्यात् नाम तदा तस्य कुत्वं जष्टुं च यदि क्रियेत तदा वागिक इति रूपं स्यात् समीचीनं कथयति उत्तरपदलोपे तु एवं खलु उत्तरपदलोपः अत्र यः उच्यमानः वर्तते एतेन वार्तिकेन नाम इतः पूर्वं सूत्रेण एव भवान् यदि लोपं साधयितुं गच्छति तर्हि समस्याः वर्तन्ते स्थानिवद्भावेन तत्र कुत्वजष्टयोः कथञ्चिदपि अपायः न भवति इति कथयति उत्तरपदलोपे तु नाम एतेन वार्तिकेन यदि समग्रस्य उत्तरपदस्य लोपः क्रियते तर्हि तु अज्झलादेशत्वेन स्थानिवत्वाभावात् तुल्यावधिकया भसंज्ञया सुप्तिङन्तं पदमिति पदसंज्ञा बाध्यते इति नाम उत्तरपदस्य एव यदि लोपः कृतः तर्हि पश्यन्तु तत्र कस्यचन एकस्य एव आकारस्य लोपः न भवति एवं खलु तदेव कथयति तत्र समग्रस्यापि उत्तरतः विद्यमानः यावानपि भागः वर्तते तस्य सर्वस्यापि तत्र लोपः भवति एवं किल कथयति उत्तरपदलोपे तु अज्झलादेशत्वेन अत्र अच् एकः पठितः हल् एकः च पठितः सत्यं नाम तत्र अचः अपि वर्तन्ते हलः अपि वर्तन्ते एवं खलु उत्तरपदे अचः एव वर्तन्ते इति नास्ति खलु हलः एव च वर्तन्ते इति अपि नास्ति खलु मानव कथयति स्थानिवत्वाभावात् तथा चेत् स्थानिवत्वम् एव तत्र न भवति स्थानिवद्भावः एव न भवति यथा लोपः इति आदेशः तत्र केवलस्य अचः स्थाने एव न प्रवृत्तः वर्तते हलां स्थाने अपि प्रवृत्तः वर्तते यतोहि तत्र आशीर्दत्त इत्यत्र समग्रेऽपि पदे बहवः अचाः अपि वर्तन्ते हलः अपि वर्तन्ते स्थानिवद्भावस्तु तदा स्यात् यदि एकस्य एव वागा इत्यत्र विद्यमानस्य आकारस्य एव लोपः यदि स्यात् केन अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति परन्तु अधुना अत्र किं जायमानम् अस्ति केवलः अचः स्थाने एव अयम् आदेशः नास्ति अयं तु अचां स्थाने अपि वर्तते हलां स्थाने अपि वर्तते एवं खलु अतः स्थानिवद्भावः एव न भवति स्थानिवद्भावः एव न भवति तर्हि तदेव पश्यन्तु अत्र किं कथयति स्थानिवद्भावात् तुल्यावधिकया भसंज्ञया तर्हि तुल्यावधिका भसंज्ञा अत्र लभ्यते नाम यथा
आकारे सति भसंज्ञा प्राप्नोति स्म वागा इत्येतावतः भागस्य। सा भसंज्ञा इदानीं वाग् इक नाम आशीर्दत्त इत्युक्ते सति वाग् इक इत्यस्य भवत्येव। तया भसंज्ञया च सुप्तिङन्तं पदमिति पदसंज्ञा बाध्यते। नाम सुप्तिङन्तं पदमिति या पदसंज्ञा वर्तते तस्याः बाधः क्रियते। सम्यक्। पदसंज्ञा एव यदि नास्ति तर्हि तत्र चुत्वजष्ट्वयोः कुत्वजष्ट्वयोः अपि निवृत्तिः भवति। वाच् इत्यत्र यः चकारः सः तथैव तिष्ठति। एवं खलु पदसंज्ञायाः भसंज्ञया बाधः क्रियते इत्यत्र किं विनिगमकम् इति चेत् तत्तु वयम् आरम्भादेव पठन्तः स्मः। कुतः कथयति एकसंज्ञाधिकारे परत्वादिति भावः। आकडारादेका संज्ञा या परा अनवकाशा च इति अस्माभिः सिद्धान्तः आरम्भादेव सुष्ठुतया पठितः वर्तते इत्यपि वयं जानीमः। समीचीनम् इति अस्ति अत्र कश्चन विशेषः। साक्षात् एषा पङ्क्तिः तु यथावत् शेखरग्रन्थात् अपि च मनोरमाग्रन्थात् स्वीकृता वर्तते। का उत्तरवदलोपे तु अध्यलादेशत्वेन स्थाने उक्त्वा भावात् तुल्यावधिकया भसंज्ञया सुप्तिङन्तं पदमिति भसंज्ञा बाध्यते। अतः अध्यलादेशत्वस्य एवं रीत्या अत्र अर्थः अवगन्तव्यः। अतः परस्मिन् पूर्वविधौ इत्यस्य च अत्र कथं प्रवृत्तिः सोऽपि विषयः अत्र स्पष्टः स्यात्। तदनन्तरम् उद्ग्रन्थस्य इमाः पङ्क्तीः अवगन्तुमपि क्लेशो नास्ति। एवं किल इत्यस्ति विषयः। अग्रे अग्रिमः विषयः कथमिति इति कथयति। तत्र मूले पश्यामः कथं षडङ्गुलिदत्तः षडिक इति कथयति। अत्रापि अङ्गुलिदत्तशब्दस्य लोपे एवं किल नाम प्रकृतवार्तिकेन लोपः भवति। कथयति अत्रापि अङ्गुलिशब्दस्य लोपे सति नैव अङ्गुलि इत्यस्य न अङ्गुलिदत्त इत्यस्य अङ्गुलिदत्तशब्दस्य लोपे सति इकप्रत्ययाश्रितभत्वेन एवं खलु का स्थितिः जायते। षड् इक कथयति भत्वेन पदत्वाभावात् तर्हि पदत्वं न तिष्ठति खलु। जष्ट्वं दुर्लभम् इति प्रश्नः। तर्हि षकारस्य स्थाने जष्ट्वेन यः डकारः अत्र दृश्यते सिद्धे प्रयोगे सः अत्रापि न स्यात्। यथा वाचिक इत्यत्र तत्रापि यथा जष्ट्वम् अस्माभिः विविधाभिः युक्तिभिः निवर्तितः तस्य निवृत्तिः कृता तद्वत् प्रकृते अपि जष्ट्वं न खलु स्यात् वा न वा। अतः प्रकृते षडिकः इति न शशिकः इति प्रयोगः वक्तव्यः इत्यर्थः। यतोहि शश इति मूलतः प्रातिपदिकं भवति। ततः कथयति शश इति मूले पश्यन्तु शषष्ठाजादिवचनात् सिद्धम् इति वार्तिकमेव अस्ति। एवं खलु कोऽर्थः इति चेत् कथयन्नस्ति। आदौ शशः तत्र षष्ठ्यन्तं पदं भवति ठाजादिवचनात् सिद्धम् इति प्रथमान्तं पदं भवति। अस्तु कः अर्थः वर्तते इति पश्यामः। कथं प्रकृते जष्ट्वं सिद्ध्यति सतिभत्वेपि जष्ट्वं कथं सिद्ध्यति इति पश्यामः। कथयति शश शब्दस्य पूर्वपदत्वे ठाजादौ द्वितीयादचः एवं खलु। तत्र
ठाजादा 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 ऊर्ध्वं द्वितीयादचः इति खलु सूत्रमस्माभिः पूर्वं पठितं। कथयति इति सूत्रसिद्धः द्वितीयात् अचः ऊर्ध्वस्य एव लोपः। एवं खलु षडङ्गुलिदत्तः इत्यत्र विषयः प्रचलति। एवं खलु नाम शश शब्दस्य अत्र पूर्वदत्वेन शशशब्दः भवति खलु षकारान्तः संख्यावाचकः। कथयति पुनः पश्यन्तु ठाजादौ इति सूत्रसिद्धः द्वितीयात् अचः ऊर्ध्वस्यैव लोपः। द्वितीयात् अचः यः ऊर्ध्वं यः वर्तते तस्य लोपः तेन सिद्धः भवति। कथयति न त्वयम् उत्तरपदलोपः, अयम् उत्तरपदलोपो नास्ति इति वचनात् षडिक् इति सिद्ध्यति, षडिक् इति सिद्धम् इत्यर्थः। तेन षडिक् इति रूपस्य सिद्धिर्जायते खलु। शषष्ठाजादिवचनात् सिद्धं नाम ठाजादावूर्ध्वं द्वितीयादचः इत्यनेन वचनेनैव अत्र सिद्धं भवति। एवं खलु कथयति एवञ्च षडङ्गुलिदत्तः इत्यत्र डकारात् ऊर्ध्वस्य लोपे सति। एवं किल पूर्वोक्तं ठाजादा ऊर्ध्वम् इति द्वितीयाद् अचः ऊर्ध्वस्य लोपे सति इति उच्यमानमस्ति तत्र। तर्हि द्वितीयात् अचः ऊर्ध्वस्य लोपः यदि स्यात् नाम गतपङ्क्तेः अनुसारं तर्हि षड इक इति खलु स्थितिः जायते वा न वा। कथयति न तु अयम् उत्तरपदलोपः इति वचनात् षडिकः इति सिद्धम् इत्यर्थः। परन्तु तथापि जिज्ञासा अत्र इतोपि अवशिष्टा अस्ति। तेन वचनेन कथं, यतोहि इक इति आयास्यति। सत्यं सत्यं ठस्य स्थाने इक इति भविष्यति, तदनन्तरं यस्य इत्यनेन अकारलोपः भविष्यति। समीचीनं। तत्र तर्हि तथैव किं न अकारः लोपे स्थानिवद्भावेन लप्स्यते, अतः तत्र अकारान्तनिष्ठत्वेन चकारान्तनिष्ठपदत्वस्य अव्याघातः एव भविष्यति, नाम हानिर्नास्ति। अतः सः डकारः स्थास्यत्येव इति अत्र अस्याः पङ्क्तेः अभिप्रायः। अग्रे पश्यामः किं कथयन् अस्ति। एवञ्च षडङ्गुलिदत्तः इत्यत्र डकारात् ऊर्ध्वस्य लोपे सति, नाम षड इति वस्तुतः डकारात् ऊर्ध्वस्य इत्यत्र भवन्तः एवम् अवगच्छन्तु। डकारोत्तरवर्ती यः अकारः ततः ऊर्ध्वस्य लोपे सति इति अत्र अवगन्तव्यम्। कथयति डकाराकारस्य नाम डकारस्य यः अकारः वर्तते तस्य यस्य इति लोपे सति, तदेव मया इदम् उक्तमेव, तदेव अग्रे कथयन् अस्ति एषः। कथयति यस्य इति लोपे सति तस्य स्थानिवत्वेन अकारान्तस्य इकमाश्रित्य भत्वे सति तेन अकारान्तनिष्ठेन शकारान्तस्य पदत्वव्याघातात् जस्तुनिर्बाधमिति भावः। स्पष्टं चेदन् स्वादिशति सूत्रे भाष्ये इति। सम्यक्, यतोहि अत्र लक्ष्यं षडिकः वर्तते। एवं किल वागाशीर्दत्तः इत्यत्र लक्ष्यं वाचिकः वर्तते, अतः वार्तिकस्य अपेक्षा। षडिक इत्यत्र तु सूत्रेणैव सर्वापि सिद्धिः भवति इति भावः, अतः षडिक इति प्रयोगोऽपि सिद्धः भवति इति भावः। एवं किल इति एतावान् विशेषः अस्मिन् सूत्रे भवति, अस्मिन् वार्तिके भवति। अत्र नाम तदेव अपरमपि वार्तिकम् अस्माभिः पठितं ठाजादिवचनात् सिद्धम् इति।
षडिक इत्यस्य कृते एव अस्य प्रवृत्तिः विशेषेण दर्शिता। समीचीनम्। अधुना सूत्रम् अग्रिमम् अस्माभिः पठनीयं वर्तते। तत्र कथयति शेवल येषामिति शेवल इत्येवम् इत्यादिसूत्रं वर्तते। पश्यामः, पठामः। शेवलसुपरिविशालवर्णार्यमादीनां तृतीयात् एवं। तत्र शेवलसुपरिविशालवर्णार्यमादीनाम् इति षष्ठ्यन्तं पदं भवति, षष्ठीबहुवचनान्तं भवति। तृतीयात् इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनम्। अत्र विग्रहः इत्थम् उच्यते। शेवलश्च सुपरिश्च विशालश्च वरुणश्च अर्यमा च शेवल सुपरिविशालवरुणार्यमाणः। शेवलसुपरिविशालवरुणार्यमाणः आदयः येषां ते क्षन्तव्यः ते शेवलसुपरिविशालवरुणार्यमादयः तेषां शेवलसुपरिविशालवरुणार्यमादीनाम् इत्येवं षष्ठ्यन्तं भवति। तृतीयात् इति तु अस्माभिः ज्ञातमेव प्रकृते। तत्र सूत्रं बह्वचो मनुष्यनाम्नष्ठज्वा इत्यस्मात् मनुष्यनाम्नः इत्यनुवर्तते। नीतौ च तद्युक्तात् इति सूत्रम्, अनुकम्पायाम् इति सूत्रम्, अजिनान्तस्य उत्तरपदलोपश्च इत्यस्मात् सूत्रात् लोपः तद्धिताः, ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततः किं कथयति व्याख्याता पश्यामः। येषामिति अर्थात् मूले सूत्रार्थः द्रष्टव्यः। पश्यन्तु, येषां मनुष्यनाम्ना ठाजादौ परे एवं खलु, तस्यापि अनुवर्तनं वर्तते। अतः ठाजादौ परे द्वितीयात् अचः ऊर्ध्वं लोपः स्यात्। नाम द्वितीयः यः अच् वर्तते तस्मात् ऊर्ध्वं यावान् भागः वर्तते तस्य, क्षन्तव्यः, द्वितीयात् इति न, तृतीयात् अचः ऊर्ध्वं लोपः स्यात्। नाम केचन शब्दाः अपेक्षिताः तादृशाः वर्तन्ते यत्र चतुर्थादन द्वितीयात् न तृतीयात् ऊर्ध्वम् अचः लोपः अपेक्षितः वर्तते। अचः लोपः इति न, तृतीयात् अचः ऊर्ध्वं विद्यमानस्य भागस्य लोपः अपेक्षितः भवति। एवं खलु। कथयति पूर्वस्यापवादः। व्याख्याता कथयति पूर्वस्य इति ठाजादौ इत्यस्य इत्यर्थः। नाम ठाजादाव ऊर्ध्वं द्वितीयादचः इति यत् पूर्वं पठितं तस्य अयम् अपवादो भवति इति भावः। समीचीनम्। अग्रे कथयति नाम उदाहरणं प्रस्तूयते, मूलविग्रहः उच्यते। अनुकम्पितः शेवलदत्तः शेवलिकः। व्याख्याता कथयति शेवलदत्तशब्दात् ठचि तृतीयात् अचः। शेवल इत्यत्र पश्यन्तु, तृतीयः अचकः वर्तते, लकारोत्तरवर्ती अकारः यः वर्तते सः अस्ति तृतीयः अच्। एवं खलु। कथयति तृतीयादचः परस्य दत्तशब्दस्य लोपः, दत्तशब्दः तत्र लुप्यते। शेवल इक, ततः यस्येति इत्यनेन तत्र भसंज्ञा भवति। शेवल इति इत्यत्र च यः वर्तते
अकारः तस्य लोपः भवति। शेवल् इक शेवलिक सस्य ऋत्वविसर्गे सति शेवलिकः इति रूपं सिद्धं भवति। सम्यक्। शेवलिल इति कथयति अग्रे, कथयति इलचि रूपं वा न वा? तत्र शेवल इलच् अन्यानि कार्याणि जानीमः। प्रकृतसूत्रेण तृतीयात् अचः ऊर्ध्वस्य लोपः भवति। तृतीयात् ऊर्ध्वं कियान् भागः भवति, अचः ऊर्ध्वं कियान् भागः भवति तदेव। दत्त इत्येव खलु भवति, तस्य लोपः भवति तावदेव। इलचि शेवलिलः, विग्रहः तथैव। सुपरिक इति कथयति सुपरिदत्तशब्दात्, एवं खलु। इदमपि कस्यचित् नाम, मनुष्यनाम इति उच्यते। अतः अस्मात् शब्दात् कथयति सुपरिदत्तशब्दात् ठचि दत्तशब्दलोपः इति, एवं खलु। ठचः तत्र इकादेशादिकं भवति इति वयं जानीमः। समीचीनम्। अतः सुपरिकः इति रूपं सिद्धं भवति। तदनन्तरं कथयति विशालिकः इति। नाम अत्रापि अन्यानि रूपाणि अपि ज्ञेयानि। किं कथयति पश्यन्तु। विशालदत्तशब्दात् ठचि रूपम्, अर्थात् अत्रापि विशालिकः, विशालीयः, विशालिलः, परन्तु सुपरिकः इत्यत्रापि इतः पूर्वं तत्रापि एतावन्ति रूपाणि ज्ञेयानि खलु, वा न वा? सुपरिकः, सुपरिलः, सुपरिकः, सुपरिकः, सुपरियः, सुपरिलः, सम्यक्। एवमेव विशालिकः, विशालीयः, विशालिलः, सम्यक् कथयति अग्रे व्याख्याता। वरुणिक इति, वरुणशब्दात् वरुणिकः, सम्यक् ठचि परतः, तृतीयात् ऊर्ध्वस्य दत्तशब्दस्य लोपे सति। वरुणदत्तः इत्यत्र, सम्यक् सरि। तर्हि वरुणिकः, वरुणीयः, वरुणिलः, सत्यम्, इलचि वरुणिलः, एवं रीत्या क्रमशः अस्यापि रूपाणि ज्ञातव्यानि। सूत्रे अन्तिमशब्दः कः? अर्यमन्। कथयति अर्यमिकः इति, कथयति अर्यमदत्तः। अर्यमन् इति शब्दः भवति खलु। अर्यमदत्तात् अर्यमिकः इति। तर्हि अर्यमदत्तात्, दत्त इत्यस्य लोपः भवति ठचि सति, भत्वात् अलोपे सति, इकादेशे, इकादेशानन्तरं भत्वात् अलोपे सति। तत्र अर्यम इक अर्यमिकः, घनि अर्यमीयः, इलचि अर्यमिलः इति इमानि च अन्यानि अपि रूपाणि अत्र ज्ञेयानि। सम्यक् इति मूलस्थः विषयः सम्पन्नः। अत्र अग्रे व्याख्याता कथयन्नस्ति कथयति अकृतसन्धीनामेषां लोपो वक्तव्यः इति किञ्चन वार्तिकं भाष्ये वर्तते। कथयति इति वार्तिकं भाष्ये स्थितम्। कथयति तेन सुपर्याशीर्दत्तः, सुपरिकः इत्यादि सिद्ध्यति। एवं खलु। नाम सुपर्याशीर्दत्तः, सुपरि यः वर्तते तस्य आशिः या वर्तते, तया आशिषा यः दत्तः अथवा कथञ्चिदपि युक्तः अनुकूलः कश्चन विग्रहः अत्र कर्तुं शक्यते। एवं वा न? तर्हि तत्र
किम् उच्यते इति चेत् अकृतसन्धिनाम् एषा, नाम यदि क्वचित् समासकारणात् सन्धिकार्यं दृश्यमानं वर्तते तर्हि सन्धिकार्यात् पूर्वमेव सन्धिः यत्र न भवति तदा एव एतेषां लोपः वक्तव्यः, नाम एतेभ्यः तत् तृतीयात् अचः ऊर्ध्वं विद्यमानस्य लोपः वक्तव्यः। अतः सुपर्याशीर्दत्तः इत्यत्र सन्धेः पूर्वं सुपरि आशीर्दत्तः इति खलु स्थितिः भवति। सन्धेः पूर्वं तृतीयः अचकः रि इरि इत्यत्र विद्यमानः इ, तस्मात् अनन्तरं विद्यमानस्य आशीर्दत्तः इत्यस्य लोपः भवति। सुपरि इक सुपरिकः इत्यादीनि रूपाणि सिद्ध्यन्ति। यदि तथा न स्यात् तर्हि किं रूपं सिद्ध्येत वा? सुपर्याशीर्दत्तः इति यदि सन्धिः अस्ति तर्हि तर्हि तृतीयः अचकः सुपर्या इत्यत्र या यकारात् परतः यः आकारः सः अन्तिमः अच्, एवं खलु। तर्हि नाम शीर्दत्तः इत्यस्य लोपः जातः। किमवशिष्टं? सुपर्या ठच् सुपर्या इक, यस्य चेतनेन आलोपः स्यात्। सुपर्य इक सुपर्यिक इति अनिष्टं रूपं स्यात्। अतः इदं वार्तिकं भाष्ये उक्तं वर्तते। कथञ्चित् रूपं तु सुपरिकः इत्येव लभ्यते इति कृत्वा अयम् अत्र न दत्तवान्। कः? दीक्षितः। दातुं शक्यते, परन्तु अनपेक्षितत्वात् न दत्तवान् स्यात् इति भाति। अस्तु, परन्तु व्याख्यात्रा तु स्मारितम्, अथवा उद्ग्रन्थे कदाचित् स्यात्, व्याख्यानग्रन्थे, तन्नाम प्रौढमनोरमाग्रन्थे स्यात्। बालमनोरमाकारेण तु प्रदत्तम्, अस्माभिः तत्र स्पष्टता चापि सम्प्राप्ता। सम्यक्। अग्रे इदानीं सूत्रं वर्तते, अग्रिमं सूत्रम् अधुना प्रविशामः। सूत्रं वर्तते अजिनान्तस्योत्तरपदलोपश्च इति। तत्र अजिनान्तस्य इति एकं पदं भवति, षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं भवति। उत्तरपदलोपः इति प्रथमान्तं पदं भवति, च इति अव्ययं भवति। समीचीनं। प्रकृतजातिनाम्नः कन् इत्यस्मात् कन् इत्यनुवर्तते, बहुवचो मनुष्यनाम्नष्ठज्वा इत्यस्मात् मनुष्यनाम्नः इति अनुवर्तते। अनुकम्पायां तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषाम् अधिकाराः वर्तन्ते। एवं मया विग्रहः न कृतः, विग्रहः अपि ज्ञेयः। अजिनः अन्ते, अजिनः नाम अजिन इत्याख्यः शब्दः, अन्ते यस्य सः अजिनान्तः, तस्य अजिनान्तस्य बहुव्रीहि समासो भवति। उत्तरपदस्य लोपः उत्तरपदलोपः, षष्ठी तत्पुरुषसमासः। च इति अव्ययपदं भवति। समीचीनं। ततः सूत्रस्य नाम किं किम् अनुवर्तते इति तु अस्माभिः किं किम् अनुवर्तते इति तु दृष्टमेव। इदानीं सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता कथयति, व्याख्याता तु उदाहरणे प्रविष्टः, मूले अर्थः उक्तः वर्तते, तं पश्येम। कथयति अजिनान्तानां नैव अजिनान्तात् मनुष्यनाम्नः अनुकम्पायां कन्। सम्यक्। द्व्यशीतितमम् इदं सूत्रं भवति। तत्र चतुरशीतितमं सूत्रं पूर्वं व्याख्यातं ग्रन्थकारेण, द्व्यशीतितमं सूत्रम् अधुना व्याख्यायमानं वर्तते। अस्तु, किं कथयति? अजिनान्तात् नाम तादृशः शब्दः यः अजिनान्तः वर्तेत, निश्चयेन तर्हि समासः अपेक्षितः एव। मनुष्यनाम्नः सः मनुष्यनामवाचकः सः शब्दः स्यात्। अनुकम्पायां कन् नाम अनुकम्पायां गम्यमानायां कन् इति प्रत्ययो भवति। तस्य च उत्तरपदस्य लोपः अपि तत्र भवति
इति। समीचीनं। कथयति अनुकम्पितः व्याघ्राजिनः व्याघ्रकः इति। एवं किल कन्प्रत्ययः भवति व्याघ्राजिनशब्दात्। अपि च किमुक्तं तत्र पश्यन्तु सूत्रार्थं पुनः अजिनान्तात् मनुष्यवाचिनः अनुकम्पायां कन् अस्तु कन् विहितः कस्मात् व्याघ्राजिनशब्दात् तस्य च उत्तरपदलोपः। नाम अजिनान्तस्य उत्तरपदं यद् वर्तते तस्य लोपः भवति। तर्हि अजिनान्तस्य उत्तरपदं किम्? अजिन इत्येव खलु, तस्य लोपो भवति। अतः व्याघ्रकन् व्याघ्रकः इति रूपं सिद्धं भवति। एवमेव अनुकम्पितः सिंहाजिनः अग्रिमं यद् उदाहरणं वर्तते, व्याख्याता अपि अत्र किं कथयन् अस्ति तदपि पश्यामः। कथयति व्याघ्राजिन इति कस्यचिन् मनुष्यस्य नाम अस्तु, तस्मात् कनि अजिनस्य लोपः अस्तु साधितं। सिंहकः इत्यस्मिन् विषये कथयति सिंहाजिनशब्दात् कनि अजिनस्य लोपः। अत्रापि समाना एव प्रक्रिया। विग्रहे व्याघ्रशब्दस्य स्थाने सिंहशब्दस्य श्रवणं भविष्यति तावदेव। सिंहाजिनो अनुकम्पितः सिंहाजिनः सिंहकः इति कनि सति सिंहकः, अजिनशब्दस्य च लोपे सति सिंहकः इति रूपं सिद्धं भवति। समीचीनं। ततः तत्र अग्रे सूत्रं पठ्यते अधुना। किम्? अल्पे इत्यस्ति। अल्पे इत्यत्र एकमेव पदं भवति, सप्तम्यन्तं हि तत्। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तिङः सुपः तिङश्च सुपः अपि अर्थः अत्र प्राप्तः भवति, यतः प्रातिपदिकात् इत्यपि लभ्यते। किञ्च तद्धितोत्पत्तिः तु सुबन्तादेव इति वयं जानीमः। तत्र घकालतनेषु कालनाम्नः इति ज्ञापकात्। अस्तु, भवतु। नाम किं पश्यति किं कथयति व्याख्याता पश्यामः। अल्पत्वविशिष्टे वर्तमानात् यथा विहितं प्रत्ययाः स्युः। नाम अकच वा क वा कन् वा यः कोऽपि यः पूर्वं विहितः वर्तते यस्यां स्थितौ सः भवेत्। अल्पत्वविशिष्टे वर्तमानात् शब्दात् इत्यर्थः। अल्पत्वसहिते वर्तमानात् इति वा तत्र सरलतया वक्तुं शक्यते। अथवा अल्पार्थे विद्यमानं यत् प्रातिपदिकम् अथवा यत् तिङन्तं तस्मात् यथा विहितं प्रत्ययः क अथवा अकच वा अथवा अन्यः कश्चन अस्ति सः वा भवति इत्यर्थः। सम्यक् उदाह्रियते। तैलकं मूले पश्यन्तु। अल्पं तैलं तैलकम् इत्युच्यते। अल्पं तैलमिति विग्रहः भवति तैल इत्यस्मात् प्रथमान्तात् तत्र कप्रत्यये सति तैलकम् इति सिद्ध्यति। कथयति सर्वकम् उच्चकैः पचतकी इत्याद्यप्युदाहार्यं नाम इति इमानि अपि उदाहरणानि तत्र प्रस्तोतव्यानि इति भावः। सर्वकम् इत्यत्र अकच भविष्यति, उच्चकैः इत्यत्रापि अकच भविष्यति। सर्वनाम्नाम् अकच प्राक्टेः इति अधिकारवशात्। पचतकी तत्र तिङः अपि अनुवर्तनं वर्तते, अतः पचति इत्यत्र पचतकी इति अपि भविष्यति। सर्वकम् अर्थात् अल्पं सर्वं सर्वकम्। अल्पम् उच्चैः उच्चकैः, अल्पं पचति पचतकी इति च तत्र ज्ञेयम् इति भावः। सम्यक्। अग्रे सूत्रं वर्तते यत् तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे तावत् एतावानेव भागः अत्र अस्माभिः उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयीन् नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु प्रागिवीयप्रकरणस्य अस्माकं क्रमे एषः तत्र
14 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।